सकाले महता योगो नष्टः परन्तप स एवायमेवादेशं योगं प्रोक्तं पुरातन भक्तोऽस्मि सखा चेति रहस्यगीतोत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेद्विजानीयां प्रमादो भगवानिति। श्रीभगवानुवाच भूमि व्यतीतानि जन्मानि च चार्जुन तान्यहं वेद सर्वाणि न त्वं वेद परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानो धर्मस्य तदात्मानं सुधारणाय परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः तत्कालेऽहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभयक्रोधा मन्मया समुपाश्रिताः बहवो ज्ञानतपसा भूता मद्भावमागताः ये यथा मां प्रपद्यन्ते तमस्तथैव भजाम्यहम् वर्तन्ते मनुष्यानार्थ सर्वशः कामशन्तं कर्मणां सिद्धिं यजन्ते इह देवताः क्षिप्रं मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यमया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिर्न स बध्यते एवं ज्ञाता कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यजनाद्वा मोक्षसे शुभात् कर्मणो ह्यपि बौद्धव्यं बौद्धव्यं च विकर्मणः अकर्मणो च बौद्धव्यं गहना कर्मवृत्तिः कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भाः कामसंसर्गवर्जिताः ज्ञानाग्निबद्धकर्माणां तमाहुः बुधाः त्यक्त्वा कर्मफलसङ्गान् नित्यतृप्तो निराशया कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराश्रयतचित्तात्मा व्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वाणोऽपीतकिल्बिषं यद्राज्यलाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वानपि न लिप्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञयाचरतं कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर् ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मण्येव तेन गन्तव्यं ब्रह्मकर्म समाधिना दैवमेवापरे यज्ञं योगिनां पर्युपासते ब्रह्मणावपरे यज्ञं यज्ञेनैवोपजुह्यते श्रोत्राणीन्द्रियाण्ये संयमनाग्निषु जुह्यते शब्दादिविषयानन्य इन्द्रियाग्निषु जुह्यते सर्वाणि कर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्यते ज्ञानदीपिते द्रव्ययज्ञस्तपो यज्ञा योगयज्ञस्तथा परे स्वाध्याययज्ञ यज्ञश्च
यतयः संशतव्रताः अपाने जुह्यति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणा अपरे नियताहारा प्राणान् प्राणेषु जुह्यति सर्वव्यते यज्ञविदो यज्ञप्रस्थितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्ति यज्ञस्य कुतोऽन्यं पुरुषोत्तमः एवं बहुधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एव ज्ञाता विमोक्षसे श्रेयान् द्रव्यमया ज्ञात ज्ञानयज्ञं परं तप सर्वकर्मखिलं पार्थ ज्ञानी परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्षन्ति ते ज्ञाने ज्ञानिनस्ति तदर्शिनः यज्ञात्मान पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यतो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वज्ञानप्रवयनेव वर्जिनं सन्तरिष्यसि यथैदांसि समग्नोर्भस्मात् कुरुतेऽर्जुन ज्ञानिज्ञा सर्वकर्माणि भस्मात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धि कालेनात्मनि विन्दति श्रद्धावान् ज्ञानं तत्परं संयतेन्द्रियः ज्ञानं लब्धा परां शान्तिं अचिरेणाधिगच्छति अदृश्यश्रद्धधानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसंन्यासकर्माणि ज्ञानसञ्छिन्न संशयम् आत्मवर्तनकर्माणि निवारन्ति धनञ्जय तस्मात् ज्ञानं सम्भूतम् अत्वं ज्ञानमसिनात्मना चित्वयं संशयं योगम् आस्तिष्ठोत्तिष्ठ भारत उत्तिष्ठोत्तिष्ठ भारत श्रीभगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्मसंन्यासयोगो नाम चतुर्दशोऽध्यायः।